अल्पानामपि वस्तूनां संहतिः कार्यसाधिका तृणैर्गुणत्वमापन्नैर्बध्यन्ते मत्तदन्तिनः यथा चतुर्भिः कनकं परीक्षते निगर्षणच्छेदनतापताडनैः तथा चतुर्भिः पुरुषः परीक्षते श्रुतेन शीलेन गुणेन कर्मणा आत्मनो मुखदोषेण बध्यन्ते शुकसारिकाः बकास्तत्र न बध्यन्ते मौनं सर्वार्थसाधनं वैद्यराज नमस्तुभ्यं यमराज सहोदर यमस्तु हरति प्राणान् त्वन्तु प्राणान् धनानि च यत्र विद्वज्जनो नास्ति श्लाघ्यस्तत्राल्पधीरपि निरस्तपादपे देशे एरण्डोऽपि द्रुमायते घटं भिन्द्यात् पटं छिन्द्यात् कुर्याद्रासभरोहणं येन केन प्रकारेण प्रसिद्धः पुरुषो भवेत् यादृशं वपते बीजं क्षेत्रमासाद्यकर्षकः सुकृते दुष्कृते वापि ताद्रष्ण लभते फलम् कंसंजगान कृष्णः काशी गंगा केदार पोषन रतः कंबलवंतम् नबाधते शीतम् तावत् भयाद्धिभेतव्यम् यावत् भयमनागतम् आगतंतु भयं वीक्ष नरह कुर्याद्यथोचितम् तमो नावक्ता से दधमो बहुभाषे सुवर्णे न्वनिस्तादे प्रजायते